नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केन्द्र सर्वकारः देशीय अध्यापक पुरस्काराः प्राख्यापयत्। केरळराज्यात् द्वौ अध्यापकौ अर्हौ अभवताम्। उच्चविद्यालय विभागे अनन्तपुरी कल्लार् सार्वजनीन वोकेशनल उच्चतर विद्यालय उपाध्यायः एम्.एस्. किशोर्कुमार महोदयः उन्नत विद्याभ्यास मेखलायाम् इंडियन इंस्टिट्यूट ऑफ साइंस एंड टेक्नोलॉजी प्रोफेसर B.S. मनोज महोदयश्च केन्द्र सर्वकारेण पुरस्कृतौ। लक्षद्वीप आन्ध्रोत् सार्वजनीन जूनियर बेसिक विद्यालयस्य प्रधान अध्यापकः एस्. इब्राहिम महोदयः अपि चितः अस्ति। सेप्टेम्बर् मासे अध्यापकदिने पञ्चमे दिने दिल्लीदेशे सम्पद्यमाने समारोहे राष्ट्रपति श्रीमती द्रौपदी मुर्मु पुरस्कारान् प्रदास्यति। अथ विज्ञानवार्ता। भारतसमये सेप्टेम्बर् मासस्य सप्तम-अष्टमदिनयोः रात्रौ द्विकलोननववादनादारभ्य प्रत्यूषे 25:02 यावत् पूर्णचन्द्रग्रहणं भविता। अस्मिन् समये नारङ्गकम् अथवा रक्तवर्णे चन्द्रं द्रष्टुं शक्यते। चन्द्रस्य उपरि सूर्यप्रकाशं मात्रं प्रतिफलति इत्यतः नग्ननेत्राभ्यां द्रष्टुं शक्यते इति शास्त्रज्ञाः वदन्ति। बैनोकुलर दूरदर्शिनी उपकरणानां साहाय्येन च पूर्णचन्द्रग्रहणम् अधिकं सुतार्यतया द्रष्टुं च शक्यते। भारतराष्ट्रे मुम्बै, पूना, हैदराबाद, कल्कट्टा नगरेषु सम्पूर्ण चन्द्रग्रहणं पश्येत्। एशिया राष्ट्रेषु, आफ्रिकन राष्ट्रेषु, यूरोपियन राष्ट्रेषु च चन्द्रग्रहणं द्रष्टुं शक्यते। सूर्यचन्द्रयोः मध्ये भूमेः आगमनसमये भूमेः छाया चन्द्रे पतिष्यति। अस्मिन् समये एव चन्द्रग्रहणं भविष्यति। सम्पूर्ण चन्द्रग्रहणे भूमि सूर्यचन्द्राः ऋजुरेखायामेव वर्तिष्यन्ते। धन्यवादः।